श्री यज्ञसुब्रह्मण्य महोदयानां शिष्यैः गुरुपूजा गुरु अभिवन्दनं भवति इति श्रुत्वा महान् सन्तोषः सञ्जातः। श्रीमद्भगवद्गीतायां श्रीकृष्णः यं सन्देशं दत्तवान् तस्य अनुसरणं श्री यज्ञसुब्रह्मण्य महोदयैः क्रियते। श्रीकृष्णः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः इति महान्तं सन्देशं दत्तवान्। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। स्वाश्रमोचित धर्म अनुष्ठानेन स्वधर्म अनुष्ठानेन महान् सन्तोषः भगवतः भवति। इममेव सन्देशं श्रीमध्वाचार्याः स्वविहितवृत्त्या भक्त्या भगवदाराधनमेव परमो धर्मः इति गीतातात्पर्ये दत्तवन्तः। श्रीशङ्कराचार्यैरपि अयमेव सन्देशः विशेषरूपेण प्रसारितः वर्तते। स्वधर्मानुष्ठानेन यत् पुण्यं लभ्यते तत् पुण्यम् असदृशं वर्तते। भगवान् अस्माकं यत् योग्यतायाः योग्यं तस्मिन् जन्मनि अस्माकम् अवकाशं दत्तवान्। यः अवकाशः दत्तः सः अवकाशः यदा उपयुज्यते तदानीं पुनरपि अधिकम् अवकाशं ददाति। यथा भृत्यः स्वकर्मानुष्ठानं करोति तदानीं यजमानः सन्तुष्टः तस्य पुनरपि विशेष अवकाशं ददाति। यदा भृत्यः स्वविहितकर्म न करोति अविहितकर्म करोति तदानीं यजमानः तस्य शिक्षां ददाति। अस्माकं संसारे कष्टस्य कारणं स्वकर्तव्यपरित्यागः। भगवान् समस्तशक्तः सर्वशक्तः तथापि सत्यसङ्कल्पः। अतः स्वसङ्कल्पानुसारेण स्वनियमानुसारेण सर्वेषां फलं ददाति। भगवता यत् कार्यं विहितं तत् यदि क्रियते तदानीम् अधिकम् अवकाशं। यदि अविहितं कार्यं करोति तदानीं शिक्षा दीयते। अविहितमपि योग्यं भवेत् परन्तु तस्य फलं नास्ति। यथा वैद्यः वर्तते, वैद्यः आपरेशन् करोति परन्तु तस्य सर्टिफिकेट् नास्ति तदानीं वैद्यस्यापि शिक्षा भवेत्। विना सर्टिफिकेट् यदि आपरेशन् करोति तेन रोगिणः आनुकूल्यं भवति चेदपि वैद्यस्य शिक्षा भवति। योग्यं कार्यं सत्कार्यं विहितं कार्यं कर्तव्यम् इति भगवतः सन्देशः भगवद्गीतासन्देशः। तादृशसन्देशानुसारेण यज्ञसुब्रह्मण्य महोदयः वेदप्रसारं धर्मप्रसारं भक्तिप्रसारं ज्ञानप्रसारं करोति इति अस्माभिः प्रत्यक्षं दृष्ट्वा महान् सन्तोषः सञ्जातः। श्री यज्ञसुब्रह्मण्य महोदयस्य वयं महाशाला इति अङ्कनं दद्मः। महागृहस्थः विशेषरूपेण देवस्थानस्य निर्माणं भगवद्गीताप्रचारः
वेदप्रचारः यदा शङ्कराचार्यैः वेदरक्षणार्थं यः प्रयत्नः कृतः तस्य पुनः अनुसरणं यज्ञसुब्रह्मण्यमहोदयैः क्रियते। अस्य सर्वस्यापि सत्कार्यस्य मूलकारणं श्री शृङ्गेरी जगद्गुरूणाम् अनुग्रहः, शारदा अनुग्रहः इति वयं भावयामहे। शारदा प्रतिष्ठानेन शारदा सेवया यज्ञसुब्रह्मण्यमहोदयस्य विशेषभाग्यं विशेष अनुग्रहः वर्तते। तादृश अनुग्रहेण तेन महत् कार्यं सर्वत्र प्रचलत् वर्तते। यज्ञसुब्रह्मण्यमहोदयैः अस्माकं सत्कार्यार्थं विशेषप्रोत्साहः कृतः। अतः तस्य विशेष अनुग्रहः भवतु इति श्रीकृष्णमुख्यप्राणस्य समीपे अपि अस्माभिः प्रार्थना क्रियते। शिष्याः मिलित्वा श्रीयज्ञसुब्रह्मण्यमहोदयानां यां सेवां कुर्वन्ति तया सेवया शिष्याणामपि विशेष अनुग्रहः भवतु। यज्ञसुब्रह्मण्यमहोदयेन पुनरपि इतोपि अतिशयेन सत्कार्यं प्रचलतु इति अस्मिन् सन्दर्भे वयं प्रार्थनां समर्पयामः।